स्नापयामि। ओम आप्याय स्वसमेत देवस्पदस्तोम वृष्णियम्म भवावाजत् संगदे संतेपयागुं समयन्तवाना संवृष्णयान्यभिमातिशाः आप्यायमानोऽमृताय सोमा द्विविस्रवागस्कृतमानि विश्वा पय पृथिव्यां पय गोषधीषु पयोनिभ्यन्तरिक्षे पयोदाम्ब क्षीरेण स्नापयामि। ओम जन्नो देवीरविष्टया आपाववन्त वेतये सिंहरविस्रवन्तनः क्षीरेण स्नापयामि। हरिः ओम सत्यं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातु वेदजम् सिन्नोस्तद्विपदे शञ्चतुष्पदे ॐ शान्तिः सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रपादो स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गरम् पुरुष एवेदकं सर्वम् यद्भूतं यश्च भव्यम् उतामृतत्वस्येदानः यदन्नेनातिरोहते एतावानस्य महिमः अतोऽध्यायागुस्य पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्पवदेत् पुरुषः पादोऽस्येह भवात्मनः अतो विश्वम्यक्रामतो शासनानसने अभि ओम तस्मात् विराट जायत विराजो अधिपुरुषः स जातोच्चरिच्यता पश्चाद्भूमिमधोपरः यत्पुरुषेण अभिषयः देवा यज्ञवतन्वता वसन्तोऽस्यासीदाज्यम् ग्रीष्म यज्ञस्य रक्तवेः सप्तास्यासंवरिदयः त्रिसप्तः समितकृताः देवा यज्ञन्दन्धाना अबद्धन् ओम अथ पुरुषो ह वै नारायणो कामयता ओम प्रजासृजेयेते नारायणात् प्राणो जायते मनस्सर्वेन्द्रियाणि च खं वा यज्ज्योतिरापा पृथिवी विश्वस्य धारिणे नारायणात् ब्रह्मा जायते नारायणा रुद्रो जायते नारायणादिन्द्रो जायते नारायणा प्रजापतय प्रजायन्ते नारायणाद्वादशादित्याः रुद्रावसवस्तर्वाणि च चन्दागुंजे नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते तेन अंतर्बहिश्च नारायणः नारायण एवेदकं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यात शुद्धो देव एको नारायणः न द्वितीयोऽश्च कश्चित्।